श्री सरस्वती रचितं मनोनियमनम् आशीविषविषविषमैः निमिषोन्मेषैर्निषवितैर्विषयैः अलमधुना कलयेथाः मानसमिहि कामयूखचूडालम् अहमिति मतिमति हेये वारयकाये निरन्तरापाये परशिवपदाभिधेयं ब्रह्मणि सदये निधेहितां हृदये चलदलदलचञ्चलमिमम् अचलवदचलं प्रतीत्य किल कायं मुह्यसि शिवपदविमुखं यातं दिनमिदमेवं श्वः किल भविता सुमेरुरपि हस्त इति नित्यं भावयता भवता कतिचित्तमेरवो लब्धाः कतिधा हृदनुबभूविथ तरुतृणकृमियोनिचक्रचङ्क्रमणम् दिष्ट्यामानुषभावात् पारस्पृगिवासि मात्विह प्रमदः प्राकृतभोगावसरे तां यसि चेतो मुधाकुतो हेतोः न्यग्रोधबीजमुक्त्वा शोचन्निव नाम्रमस्येति इज्यातीर्थव्रज्या प्रव्रज्या वा सतां समज्या वा आस्तामयि भवतरणं लघुतवकरणं मनश्शिवस्मरणम् परयुवतिदीपिकायाम् अप्रतिरूपं निरीक्ष्यबतरूपं मोहान्निपत्य चेतः पतङ्गमा त्वं क्षयं याहि भवमिष पृथुविषशमनः मानसभिषगेश शङ्करः सेव्यः प्रथमो दैव्यो भिषगिति यं किल जननी श्रुतिस्वयं प्राह अतिसरसैरन्नरसैः रन्नरसै भुजिकर्मी भूतस्य प्रायो वपुषः किमित्युपस्कुरुष पत्रफलमात्रसुलभे कामितफलदे प्रभौ स्थिते साम्बे भजसे कृपणं नृपशुं दुःसेव्यं कथं चेतः आप्रातरादिनान्तात् आ पुनश्चिदाप्रातः व्यापारान्तरहायं व्याप्रियतामिन्दुचूडचरणाब्ज दुष्पूरकुक्षिपरिपूरणपारवश्यात् कर्पूरगौरवपुषं पुरुषं विहाय अन्यं किमाश्रयसि हन्त सखे मनस्त्वम् ధ్యం భజస్వ శ్రీ సదాశివేంద్ర రచితం మనోనియమనం సంపూర్ణం